श्रीगणेश वज्रपञ्जर स्तोत्रम् ध्यानम् त्रिनेत्रं गजास्यं चतुर्बाहुधारम् परस्वादिशस्त्रैर्युतं बालचन्द्रं नराकारदेहं सदा योगशान्तं गणेशं भजे सर्ववन्द्यं परेशं विन्दुरूपो वक्रतुण्डो रक्षतु मे हृदि स्थितः देहाश्चतुर्विधास्तत्त्वाधारः सनातनः देहमोहायुतं ह्येक दन्तः सोऽहं स्वरूपधृक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः महोदरस्तथा देवो नानाबोधान् प्रतापवान् सदा रक्षतु मे बोधा नन्दसंस्थो ह्यहर्निशं संख्यान् रक्षतु सांख्येशो गजाननः सुसिद्धिदः असत्येषु स्थितं मांसा लम्बोदरश्च रक्षतु सत्सु स्थितं सुमोहेन विकटो मां परात्परः रक्षतु भक्तवात्सल्यात् सदैकामृतधारकः आनन्देषु स्थितं नित्यं मां रक्षतु समात्मकः विघ्नराजो महाविघ्नैर्नानाखेलकरः प्रभुः अव्यक्तेषु स्थितं नित्यं धूम्रवर्णः स्वरूपधृक् मां रक्षतु सुखाकारः सहजः सर्वपूजितः स्वसंवेद्येषु संस्थन् मां गणेशः स्वस्वरूपधृक् रक्षतु योगभावेन संस्थितो भवनायकः अयोगेषु स्थितं नित्यं मां रक्षतु गणेश्वरः निवृत्तिरूपधृक् साक्षात् समाधिसुखे रतः योगशान्तिधरो मां तु रक्षतु योगसंस्थितं गणाधीशः प्रसन्नात्मा सिद्धिबुद्धिसमन्वितः पुरो मां गजकर्णश्च रक्षतु विघ्नहारकः वाहन्यां याम्याञ्च नैऋत्यां चिन्तामणिर्वरप्रदः रक्षतु पश्चिमे ढुण्ढिर्हेरम्बो वायुदिक् स्थितं विनायकश्चोत्तरे तु प्रमोदश्चेसदिक् स्थितम् ऊर्ध्वं सिद्धिपतिः पातु बुद्धिशोथः स्थितं सदा सर्वाङ्गेषु मयूरेशः पातु मां भक्तिलालसः यत्र तत्र स्थितं मां तु सदा रक्षतु योगपः परशुपाशसंयुक्तो वरदाभयधारकः इदं गणपतेः प्रोक्तं वज्रपञ्जरकं परं धारयस्व महादेव विजयी त्वं भविष्यसि य इदं पञ्जरं धृत्वा यत्र कुत्र स्थितो भवेत् न तस्य जायते क्वापि भयं नानास्वभावजं यः पठेत् पञ्जरं नित्यं स ईप्सितमवाप्नुयात् वज्रसारतनुर्भूत्वा चरेत् सर्वत्र मानवः त्रिकालं यः पठेत् नित्यं स गणेशः इवापरः निर्विघ्नः सर्वकार्येषु ब्रह्मभूतो भवेन्नरः यः शृणोति गणेशस्य पञ्जरं वज्रसंज्ञकम् आरोग्यादिसमायुक्तो भवते गणपप्रियः धनं धान्यं पशून् विद्या मायुष्यं पुत्रपौत्रकं सर्वसम्पत्समायुक्त मैश्वर्यं पठनान् लभेत् नाभयं तस्य वज्रात्तु चक्राचूलाद् भवेत् कदा शङ्करादेर्महादेव पठनादस्य नित्यशः यं यं चिन्तयते मर्त्य तं तं प्राप्नोति शाश्वतं पठनादस्य विघ्नेश पञ्जरस्य निरन्तरं लक्षावृत्तिभिरेवं सा सिद्धपञ्जरको भवेत् स्तम्भयेदपि सूर्यं तु ब्रह्माण्डं वसमानयेत्
एवमुक्त्वा गणेशानो अन्तर्दधे मुनिसत्तम। शिवो देवादिभिर्युक्तो हर्षितः सम्बभूवः। इति श्रीमन्मुद्गले महापुराणे धूम्रवर्णचरिते वज्रपञ्जरकथनं नाम 13विंशोऽध्यायः। श्रीगणेशवज्रपञ्जरस्तोत्रम्। ध्यानम्। त्रिनेत्रं गजास्यं चतुर्बाहुधारम् परस्वादिशस्त्रैर्युतं बालचन्द्रम् नराकारदेहं सदा योगशान्तं गणेशं भजे सर्ववन्द्यं परेशं। विन्दुरूपो वक्रतुण्डो रक्षतु मे हृदि स्थितः। देहाश्चतुर्विधांस्तत्त्वाधारः सनातनः। देहमोहायुतं ह्येक दन्तः सोऽहं स्वरूपधृक्। देहिनं मां विशेषेण रक्षतु भ्रमनाशकः। महोदरस्तथा देवो नानाबोधान् प्रतापवान्। सदा रक्षतु मे बोधा नन्दसंस्थो ह्यहर्निशम्। संख्यान् रक्षतु साङ्ख्येशो गजाननः सुसिद्धितः। असत्येषु स्थितं मांसा लम्बोदरश्च रक्षतु। सत्सु स्थितं सुमोहेन विकटो मां परात्परः। रक्षतु भक्तवात्सल्यात् सदैकामृतधारकः। आनन्देषु स्थितं नित्यं मां रक्षतु समात्मकः। विघ्नराजो महाविघ्नैर्नानाखेलकरः प्रभुः। अव्यक्तेषु स्थितं नित्यं धूम्रवर्णः स्वरूपधृक्। मां रक्षतु सुखाकारः सहजः सर्वपूजितः। स्वसंवेद्येषु संस्थन् मां गणेशः स्वस्वरूपधृक्। रक्षतु योगभावेन संस्थितो भवनायकः। अयोगेषु स्थितं नित्यं मां रक्षतु गणेश्वरः। निवृत्तिरूपधृक् साक्षात् समाधिसुखे रतः। योगशान्तिधरो मां तु रक्षतु योगसंस्थितं। गणाधीशः प्रसन्नात्मा सिद्धिबुद्धिसमन्वितः। पुरो मां गजकर्णश्च रक्षतु विघ्नहारकः। वाहन्यां याम्याञ्च नैऋत्यां चिन्तामणिर्वरप्रदः। रक्षतु पश्चिमे ढुण्ढिर्हेरम्बो वायुदिक् स्थितं। विनायकश्चोत्तरे तु प्रमोदश्चेसदिक् स्थितम्। ऊर्ध्वं सिद्धिपतिः पातु बुद्धिशोथः स्थितं सदा। सर्वाङ्गेषु मयूरेशः पातु मां भक्तिलालसः। यत्र तत्र स्थितं मां तु सदा रक्षतु योगपः। परशुपाशसंयुक्तो वरदाभयधारकः। इदं गणपतेः प्रोक्तं वज्रपञ्जरकं परं। धारयस्व महादेव विजयी त्वं भविष्यसि। य इदं पञ्जरं धृत्वा यत्र कुत्र स्थितो भवेत् न तस्य जायते क्वापि भयं नानास्वभावजम्। यः पठेत् पञ्जरं नित्यं स ईप्सितमवाप्नुयात्। वज्रसारतनुर्भूत्वा चरेत् सर्वत्र मानवः। त्रिकालं यः पठेत् नित्यं स गणेशः इवापरः। निर्विघ्नः सर्वकार्येषु ब्रह्मभूतो भवेन्नरः। यः शृणोति गणेशस्य पञ्जरं वज्रसंज्ञकम् आरोग्यादिसमायुक्तो भवते गणपप्रियः। धनं धान्यं पशून् विद्या मायुष्यं पुत्रपौत्रकं सर्वसम्पत्समायुक्त मैश्वर्यं पठनाल्लभेत्। नाभयं तस्य वज्रात्तु चक्राचूलाद् भवेत् कदा। शङ्करादेर्महादेव पठनादस्य नित्यशः
यं यं चिन्तयते मर्त्य तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् लक्षावृत्तिभिरेवं सा सिद्धपञ्जरको भवेत् स्तम्भयेदपि सूर्यन्तु ब्रह्माण्डं वसमानयेत् एवमुक्त्वा गणेशानो अन्तर्दधे मुनिसत्तम शिवो देवादिभिर्युक्तो हर्षितः सम्बभूवः इति श्रीमन्मुद्गले महापुराणे धूम्रवर्णचरिते वज्रपञ्जरकथनं नाम 23 श्रीगणेशवज्रपञ्जरस्तोत्रम् ध्यानम् त्रिनेत्रं गजास्यं चतुर्बाहुधारम् परस्वादिशास्त्रैर्युतं बालचन्द्रम् नराकारदेहं सदा योगशान्तं गणेशं भजे सर्ववन्द्यं परेशं विन्दुरूपो वक्रतुण्डो रक्षतु मे हृदि स्थितः देहाश्चतुर्विधास्तत्त्वाधारः सनातनः देहमोहायुतं ह्येक दन्तः सोऽहं स्वरूपधृक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः महोदरस्तथा देवो नानाबोधान् प्रतापवान् सदा रक्षतु मे बोधा नन्दसंस्थो ह्यहर्निशं संख्यान् रक्षतु साङ्ख्येशो गजाननः सुसिद्धिदः असत्येषु स्थितं मांसा लम्बोदरश्च रक्षतु सत्सु स्थितं सुमोहेन विकटो मां परात्परः रक्षतु भक्तवात्सल्यात् सदैकामृतधारकः आनन्देषु स्थितं नित्यं मां रक्षतु समात्मकः विघ्नराजो महाविघ्नैर्नानाखेलकरः प्रभुः अव्यक्तेषु स्थितं नित्यं धूम्रवर्णः स्वरूपधृक् मां रक्षतु सुखाकारः सहजः सर्वपूजितः स्वसंवेद्येषु संस्थन् मां गणेशः स्वस्वरूपधृक् रक्षतु योगभावेन संस्थितो भवनायकः अयोगेषु स्थितं नित्यं मां रक्षतु गणेश्वरः निवृत्तिरूपधृक् साक्षात् समाधिसुखे रतः योगशान्तिधरो मां तु रक्षतु योगसंस्थितं गणाधीशः प्रसन्नात्मा सिद्धिबुद्धिसमन्वितः पुरो मां गजकर्णश्च रक्षतु विघ्नहारकः वाहन्यां याम्याञ्च नैऋत्यां चिन्तामणिर्वरप्रदः रक्षतु पश्चिमे ढुण्ढिर्हेरम्बो वायुदिक् स्थितं विनायकश्चोत्तरे तु प्रमोदश्चेसदिक् स्थितम् ऊर्ध्वं सिद्धिपतिः पातु बुद्धिशोथः स्थितं सदा सर्वाङ्गेषु मयूरेशः पातु मां भक्तिलालसः यत्र तत्र स्थितं मां तु सदा रक्षतु योगपः परशुपाशसंयुक्तो वरदाभयधारकः इदं गणपतेः प्रोक्तं वज्रपञ्जरकं परं धारयस्व महादेव विजयी त्वं भविष्यसि य इदं पञ्जरं धृत्वा यत्र कुत्र स्थितो भवेत् न तस्य जायते क्वापि भयं नानास्वभावजं यः पठेत् पञ्जरं नित्यं स ईप्सितमवाप्नुयात् वज्रसारतनुर्भूत्वा चरेत् सर्वत्र मानवः त्रिकालं यः पठे नित्यं स गणेशः इवापरः निर्विघ्नः सर्वकार्येषु ब्रह्मभूतो भवेन्नरः यः शृणोति गणेशस्य पञ्जरं वज्रसंज्ञकम् आरोग्यादिसमायुक्तो भवते गणपप्रियः धनं धान्यं पशून् विद्या
मायुष्यं पुत्रपौत्रकं सर्वसम्पत्समायुक्त मैश्वर्यं पठनाल्लभेत नाभयं तस्य वज्रात्तु चक्राचूलाद् भवेत् कदा शङ्करादेर्महादेव पठनादस्य नित्यशः यं यं चिन्तयते मर्त्य तं तं प्राप्नोति शाश्वतं पठनादस्य विघ्नेश पञ्जरस्य निरन्तरं लक्षावृत्तिभिरेवं सा सिद्धपञ्जरको भवेत् स्तम्भयेदपि सूर्यन्तु ब्रह्माण्डं वसमानयेत् एवमुक्त्वा गणेशानो अन्तर्दधे मुनिसत्तम शिवो देवादिभिर्युक्तो हर्षितः सम्बभूवः इति श्रीमन्मुद्गले महापुराणे धूम्रवर्णचरिते वज्रपञ्जरकथनं नाम 23 श्रीगणेशवज्रपञ्जरस्तोत्रम् ध्यानम् त्रिनेत्रं गजास्यं चतुर्बाहुधारं परस्वादिशस्त्रैर्युतं भालचन्द्रं नराकारदेहं सदा योगशान्तं गणेशं भजे सर्ववन्द्यं परेशं विन्दुरूपो वक्रतुण्डो रक्षतु मे हृदि स्थितः देहाश्चतुर्विधास्तत्त्वाधारः सनातनः देहमोहायुतं ह्येक दन्तः सोऽहं स्वरूपधृक् देहिनं मां विशेषेण रक्षतु भ्रमनाशकः महोदरस्तथा देवो नानाबोधान् प्रतापवान् सदा रक्षतु मे बोधा नन्दसंस्थो ह्यहर्निशं संख्यान् रक्षतु साङ्ख्येशो गजाननः सुसिद्धिदः असत्येषु स्थितं मांसा लम्बोदरश्च रक्षतु सत्सु स्थितं सुमोहेन विकटो मां परात्परः रक्षतु भक्तवात्सल्यात् सदैकामृतधारकः आनन्देषु स्थितं नित्यं मां रक्षतु समात्मकः विघ्नराजो महाविघ्नैर्नानाखेलकरः प्रभुः अव्यक्तेषु स्थितं नित्यं धूम्रवर्णः स्वरूपधृक् मां रक्षतु सुखाकारः सहजः सर्वपूजितः स्वसंवेद्येषु संस्थन् मां गणेशः स्वस्वरूपधृक् रक्षतु योगभावेन संस्थितो भवनायकः अयोगेषु स्थितं नित्यं मां रक्षतु गणेश्वरः निवृत्तिरूपधृक् साक्षात् समाधिसुखे रतः योगशान्तिधरो मां तु रक्षतु योगसंस्थितं गणाधीशः प्रसन्नात्मा सिद्धिबुद्धिसमन्वितः पुरो मां गजकर्णश्च रक्षतु विघ्नहारकः वाहन्यां याम्याञ्च नैऋत्यां चिन्तामणिर्वरप्रदः रक्षतु पश्चिमे ढुण्ढिर्हेरम्बो वायुदिक् स्थितं विनायकश्चोत्तरे तु प्रमोदश्चेसदिक् स्थितम् ऊर्ध्वं सिद्धिपतिः पातु बुद्धिशोथः स्थितं सदा सर्वाङ्गेषु मयूरेशः पातु मां भक्तिलालसः यत्र तत्र स्थितं मां तु सदा रक्षतु योगपः परशुपाशसंयुक्तो वरदाभयधारकः इदं गणपतेः प्रोक्तं वज्रपञ्जरकं परं धारयस्व महादेव विजयी त्वं भविष्यसि य इदं पञ्जरं धृत्वा यत्र कुत्र स्थितो भवेत् न तस्य जायते क्वापि भयं नानास्वभावजं यः पठेत् पञ्जरं नित्यं स ईप्सितमवाप्नुयात् वज्रसारतनुर्भूत्वा चरेत् सर्वत्र मानवः त्रिकालं यः पठेत् नित्यं स गणेशः इवापरः
निर्विघ्नः सर्वकार्येषु ब्रह्मभूतो भवेन्नरः। यः शृणोति गणेशस्य पञ्जरं वज्रसंज्ञकम् आरोग्यादिसमायुक्तो भवते गणपप्रियः। धनं धान्यं पशून् विद्या मायुष्यं पुत्रपौत्रकं सर्वसम्पत्समायुक्त मैश्वर्यं पठनान् लभेत्। नाभयं तस्य वज्रात्तु चक्राचूलाद् भवेत् कदा। शङ्करादेर्महादेव पठनादस्य नित्यशः। यं यं चिन्तयते मर्त्य तं तं प्राप्नोति शाश्वतं। पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम्। लक्षावृत्तिभिरेवं सा सिद्धपञ्जरको भवेत्। स्तम्भयेदपि सूर्यन्तु ब्रह्माण्डं वसमानयेत्। एवमुक्त्वा गणेशानो अन्तर्दधे मुनिसत्तम। शिवो देवादिभिर्युक्तो हर्षितः सम्बभूवः। इति श्रीमन्मुद्गले महापुराणे धूम्रवर्णचरिते वज्रपञ्जरकथनं नाम 23 श्रीगणेशवज्रपञ्जरस्तोत्रम्। ध्यानम्। त्रिनेत्रं गजास्यं चतुर्बाहुधारम् परस्वादिशास्त्रैर्युतं बालचन्द्रम्। नराकारदेहं सदा योगशान्तं गणेशं भजे सर्ववन्द्यं परेशं। बिन्दुरूपो वक्रतुण्डो रक्षतु मे हृदि स्थितः। देहाश्चतुर्विधांस्तत्त्वाधारः सनातनः। देहमोहायुतं ह्येक दन्तः सोऽहं स्वरूपधृक्। देहिनं मां विशेषेण रक्षतु भ्रमनाशकः। महोदरस्तथा देवो नानाबोधान् प्रतापवान्। सदा रक्षतु मे बोधा नन्दसंस्थो ह्यहर्निशम्। संख्यान् रक्षतु साङ्ख्येशो गजाननः सुसिद्धिदः। असत्येषु स्थितं मांसा लम्बोदरश्च रक्षतु। सत्सु स्थितं सुमोहेन विकटो मां परात्परः। रक्षतु भक्तवात्सल्यात् सदैकामृतधारकः। आनन्देषु स्थितं नित्यं मां रक्षतु समात्मकः। विघ्नराजो महाविघ्नैर्नानाखेलकरः प्रभुः। अव्यक्तेषु स्थितं नित्यं धूम्रवर्णः स्वरूपधृक्। मां रक्षतु सुखाकारः सहजः सर्वपूजितः। स्वसंवेद्येषु संस्थन् मां गणेशः स्वस्वरूपधृक्। रक्षतु योगभावेन संस्थितो भवनायकः। अयोगेषु स्थितं नित्यं मां रक्षतु गणेश्वरः। निवृत्तिरूपधृक् साक्षात् समाधिसुखे रतः। योगशान्तिधरो मां तु रक्षतु योगसंस्थितं। गणाधीशः प्रसन्नात्मा सिद्धिबुद्धिसमन्वितः। पुरो मां गजकर्णश्च रक्षतु विघ्नहारकः। वाहन्यां याम्याञ्च नैऋत्यां चिन्तामणिर्वरप्रदः। रक्षतु पश्चिमे ढुण्ढिर्हेरम्बो वायुदिक् स्थितं। विनायकश्चोत्तरे तु प्रमोदश्चेसदिक् स्थितम्। ऊर्ध्वं सिद्धिपतिः पातु बुद्धिशोथः स्थितं सदा। सर्वाङ्गेषु मयूरेशः पातु मां भक्तिलालसः। यत्र तत्र स्थितं मां तु सदा रक्षतु योगपः। परशुपाशसंयुक्तो वरदाभयधारकः। इदं गणपतेः प्रोक्तं वज्रपञ्जरकं परं। धारयस्व महादेव विजयी त्वं भविष्यसि। य इदं पञ्जरं धृत्वा यत्र कुत्र स्थितो भवेत् न तस्य जायते क्वापि
भयं नानास्वभावजं यः पठेत् पञ्जरं नित्यं स ईप्सितमवाप्नुयात् वज्रसारतनुर्भूत्वा चरेत् सर्वत्र मानवः त्रिकालं यः पठे नित्यं स गणेशः इवापरः निर्विघ्नः सर्वकार्येषु ब्रह्मभूतो भवेन्नरः यः शृणोति गणेशस्य पञ्जरं वज्रसंज्ञकम् आरोग्यादिसमायुक्तो भवते गणपप्रियः धनं धान्यं पशून् विद्या मायुष्यं पुत्रपौत्रकं सर्वसम्पत्समायुक्त मैश्वर्यं पठनान् लभेत नाभयं तस्य वज्रात्तु चक्राचूलाद् भवेत् कदा शङ्करादेर्महादेव पठनादस्य नित्यशः यं यं चिन्तयते मर्त्य तं तं प्राप्नोति शाश्वतम् पठनादस्य विघ्नेश पञ्जरस्य निरन्तरम् लक्षावृत्तिभिरेवं सा सिद्धपञ्जरको भवेत् स्तम्भयेदपि सूर्यन्तु ब्रह्माण्डं वसमानयेत् एवमुक्त्वा गणेशानो अन्तर्दधे मुनिषत्तम शिवो देवादिभिर्युक्तो हर्षितः सम्बभूवः इति श्रीमन्मुद्गले महापुराणे धूम्रवर्णचरिते वज्रपञ्जरकथनं नाम 23वाध्यायः। जो साधक इस गणपति वज्रपंजर स्तोत्र का पाठ करता है, भगवान गणेश उसके ऊपर प्रसन्न होते हैं एवं उसके जीवन में संपूर्ण विघ्नों का बाधाओं का नाश करते हैं, साथ ही साथ उसको अपनी अविचल भक्ति प्रदान करते हैं। इसलिए गणेश भगवान को प्रसन्न करने के लिए नित्य इस स्तोत्र का पाठ करना चाहिए। पूरा वीडियो देखने के लिए धन्यवाद। यदि चैनल में नए हैं तो चैनल को सब्सक्राइब अवश्य करें, साथ ही बेल आइकन प्रेस करें एवं कमेंट बॉक्स में अपनी राय अवश्य दें। मिलते हैं अगली वीडियो में, तब तक के लिए जय श्री कृष्ण, जय श्री राधे।